चिकित्सा स्थान 10मो अध्याय अपस्मार चिकित्सितम अध्याय। अथातो अपस्मार चिकित्सितम व्याख्यास्यामः इति इस्माह भगवान् आत्रेयः। स्मृतेरपगमं प्राहुरपस्मारं भिषग्विदः तमः प्रवेशं विवत्स चेष्टं धीसत्त्व संप्लवात्। विभ्रांत बहुदोषाणाम् अहित अशुचि भोजनात् रजस्तमोभ्यां विहते सत्त्वे दोषावृते हृदि चिंता काम भय क्रोध शोक उद्वेगादिभिस्तथा मनसि अभिहते निर्णाम अपस्मारः प्रवर्तते। धमनीभिः श्रिता दोषा हृदयं पीडयन्ति सम्पीड्यमानो व्यथते मूढो भ्रान्तेन चेतसा पश्यति असन्ति रूपाणि पतति प्रस्फुरति अपि जिह्वाक्षिभ्रू स्रवत्लालो हस्तौ पादौ च विक्षिपन् दोषवेगे च विगते सुप्तवत् प्रतिबुध्यते। पृथक् दोषैः समस्तैश्च वक्ष्यते स चतुर्विधः कंपते प्रदशेद्दन्तान् फेनोद्वामी श्वसिति अपि परुषारुण कृष्णानि पश्यद्रूपाणि च अनिलात्। पीतफेन अंग वक्राक्षः पीत अश्रीग रूपदर्शनः सतृष्ण उष्ण अनल व्याप्त लोकदर्शी च पक्तिकः। शुक्लफेनांग वक्राक्षः शीतोरिष्टांगजो गुरुः पश्यन् शुक्लानि रूपाणि श्लैष्मिको मुच्यते चिरात्। सर्वैरेतैः समस्तैस्तु लिंगैर्गेयस्त्रिदोषदः अपस्मारः स च असाध्यो यः क्षीणस्य अनवश्चयः। पक्षाद्वा द्वादशाद्वा मासाद्वा कुपिता मला अपस्माराय कुर्वन्ति वेगं किञ्चित् अथान्तरम्। तैरावृतानां हृत्स्रोतो मनसां सम्प्रबोधनं तीक्ष्णैरादौ भिषक् कुर्यात् कर्मभिर्वमनादिभिः वातिकं वस्ति भूयिष्ठैः पैतं प्रायो विरेचनैः श्लैष्मिकं वमन प्रायैरपस्मारमुपाचरेत्। सर्वतः सुविशुद्धस्य सम्यग् आश्वासितस्य च अपस्मार विमोक्षार्थं योगान् समसमानान् शृणु। गोसकृद्रसदधि अम्ल क्षीरमूत्रैः समैर्घृतं सिद्धं पिबेद अपस्मार कामलाज्वरनाशनम् इति पंचगव्यं घृतम्। द्वे पंचमूल्यौ त्रिफलारजन्यौ कुटजत्वचं सप्तपर्णम् अपामार्गं नीलिनीं कटुरोहिणीं सम्पाकं फल्गुमूलं च पौष्करं सदुरालभं द्विफलानि जलद्रोणे पक्त्वा पादौ अशेषिते भार्गिं पाठां त्रिकटुकं त्रिवृतां निचूलानि च श्रेयसीं आडकीं मुरुवां दन्तीं भूनिं चित्रकौ द्वे सारिवे रोहिषं च भूतिकं मदयन्तिकां क्षिपेत् पिष्ट्वा अक्षमात्राणि तेन प्रस्थं घृतात् पचेत्। गोसकृद्रसदधि अम्ल क्षीरमूत्रैश्च तत्समयि पंचगव्यमिति ख्यातं महत् तदमृतोपमम्। अपस्मारे तथा उन्मादे स्वयथु उदरेषु च उल्मार्ष पाण्डरोगेषु कामलायां हलिमके शस्यते घृतम् एतत्तु प्रयोक्तव्यं दिने दिने अलक्ष्मी ग्रहरोगग्नं चातुर्थक विनाशनम् इति महापंचगव्यं घृतम्। ब्राह्मी रस वचाकुष्ठ शंखपुष्पिभिरेव च पुराणं घृतम् उन्माद अलक्ष्मी अपस्मार पापनुत्। घृतं सैन्धव हिंगुभ्यां वास्ते चतुर्गुणे मूत्रे सिद्धम अपस्मार हृद्ग्रह आमय नाशनम्। वचा संपाक कैटर्य वहस्था हिंगुचोरकै सिद्धं फलं कषायुक्तैर्वातश्लेष्मात्मके घृतम्। तैलप्रस्थं घृतप्रस्थं जीवनीयै फलोन्मितै क्षीरद्रोणे पचेत् सिद्धम् अपस्मार विनाशनम्। कंसे क्षीरैक्षुरसयोः कास्मर्ये अष्टगुणे रसे कार्षिकैर्जीवनीयैश्च घृतप्रस्थं विपाचयेत्
वातपित्तोद्भवं क्षिप्रम् अपस्मारं नियच्छति तद्वत् काशवीदारी इक्षुकुशक्वाथ श्रितं घृतम्। अधुकद्विपले कल्के द्रोणे च अमलकी रसात् तद्वत् सिद्धो घृतप्रस्थः पित्तपस्मारभेषजम्। अभ्यङ्गः षाट्सपं तैलं वस्तमूत्रे चतुर्गुणे सिद्धं स्याद् गोसकृत् मूत्रैः स्नानोत्सादनम् एव च। कटवीनिम्ब कटुअङ्ग मधुसिघृतचं रसे सिद्धं मूत्र समं तैलम् अभ्यङ्गार्थे प्रशस्यते। पलङ्कसा वचापथ्या वृश्चिकाली अर्कसर्षपै जटिला पूतना केशी नाकुली हिङ्गुचोरकै लसुन अतिरसा चित्रा कुष्ठैर्विड्विश्च पक्षिणां मांसाशिना मिथालाभं वस्तमूत्रे चतुर्गुणे सिद्धम् अभ्यञ्जनं तैलम् अपस्मार विनाशनम् एतश्चैव औषधै कार्यं धूपनं सप्रलेपनम्। पिप्पलिं लवणं चित्रां हिङ्गुशिवाटिकां काकोलिं सर्षपान् काकनासां कैटर्यचन्दने सुनस्कन्धस्ति नखरान् परशुकां चेति पेशयेत् वस्तमूत्रेण पुष्यक्षे प्रदेह स्यात् स धूपनः। अपेतराक्षसी कुष्ठ पूतनाकेशी चोरकै उत्सादनं मूत्रपिष्टैर्मूत्रैर् एव अवसेचनं जलौकः सकृता तद्वद् दग्धैर्वा वस्तरोमभिः खरास्तिभिर्हस्तिनखैस्तथा कोपुच्छलोमभिः। कपिलानां गवां मूत्रं नावनं परमं हितं स्वश्रीगालबिडालानां सिंहादीनां च सस्यते। वार्गी वचा नागदन्ती श्वेता विषाणिका ज्योतिष्मती नागदन्ती पादोक्ता मूत्रपेशिताः योगास्त्रयो अतः षड् बिन्दून् पञ्च वा नावयेद्भिषक्। त्रिफलाव्यवस पीतद्रु यवच्छार फणिज्जगै श्यामा अपमार्ग कारञ्ज फलैर्मूत्रे अथ वस्तजे साधितं नावनं तैलम् अपस्मार विनाशनम्। पिप्पली वृश्चिकाली च कुष्ठं च लवणानि च भार्गी च चूर्णितं नस्तः कार्यं प्रदमनं परम्। कायस्थां शारदान् मुद्गान् मुस्ताउशीरयवांस्तथा सव्यवसान् वस्तमूत्रेण पिष्ट्वा वर्तिः प्रकल्पयेत् अपस्मारे तथा उन्मादे सर्पदष्टे गरार्दिते विषपीते जलमृते चैताः शिवमृतोपमाः। मुस्तं वयस्तां त्रिफलां कायस्थां हिङ्गु साद्बलं व्योसं मासान् यवान् मूत्रैर्वास्तमैष ऋषभैस्त्रिभिः पिष्ट्वा कृत्वा च तां वर्तिम् अपस्मारे प्रयोजयेत् किलासे च तथा उन्मादे जोरेषु विषमेषु च। पुष्य उद्धृतं सुनः पित्तम् अपस्मारग्नम् अञ्जनं तदेव सर्पिषा युक्तं धूपनं परमं मतम्। नकुल उलुक मार्जार गृध्र कीट हिकाकजै तुण्डैः पक्षैः पुरुषैश्च धूपनं कारयेद्भिषक्। आभिः क्रियाभिः सिद्धाभिर्हृदयं सम्प्रबुध्यते श्रुतांसि च अपि शुध्यन्ति ततः संज्ञां स विन्दन्ति। यस्य अनुबन्धस्तु आगन्तुर्दोषलिङ्ग अधिकाकृतिः दृश्यते तस्य कार्यं स्याद् आगन्तून्मादभेषजम्। अनन्तरम् उवाच इदम् अग्निवेश कृताञ्जलिः भगवन् प्राक् समुद्दिष्टः श्लोकस्थाने महागदः अतत्त्व अभिनिवेशो यस्तद्हेतु आकृतिभेषजम् तत्र न उक्तम् अतः श्रोतुम् इच्छामि तद् इह उच्यताम्। शुश्रूषवे वचः श्रुत्वा शिष्याय आह पुनर्वसुः महागदं सौम्य शृणु सहेतु आकृतिभेषजम्। मलिन आहारशीलस्य वेगान् प्राप्तान् निगृह्णतः शीतोष्ण स्निग्धरुक्षाद्यैर्हेतुभिश्च अतिसेवितैः हृदयं समुपाश्रित्य मनोबुद्धिवः शिराः दोषाः सन्दुष्य तिष्ठन्ति रजो मोहावृतात्मनः रजस्तमोभ्यां वृद्धाभ्यां बुद्धौ मनसि चावृते हृदये व्याकुले दोषैरथ मूढो अल्पचेतनः
विषमां कुरुते बुद्धिं नित्य हिताहिते अतत्व अभिनिवेशं दमाहुर आप्ता महागदम्। स्नेह स्वेदोपपन्नं तं संशुद्ध्य वमनादिभिः कृत संसर्जनं मिध्येत् अन्नपानैरुपाचरेत्। ब्राह्मी षोडशयुक्तं यत् पञ्चगव्यम् उदारितं तत्सेव्यं शङ्खपुष्पी च यच्च मेद्यं रसायनम्। सुहृदश्च अनुकलास्तं स्वप्ता धर्मार्थवादिनः संयोजयेयुर्विज्ञान धैर्य स्मृति समाधिभिः। प्रयुञ्ज्यात् तैललसुनं पयसा वा शतावरीं ब्राह्मीरसं कुष्ठरसं वचां वा मधुसंयुतां दुश्चिकित्स्यो हि अपस्मारश्चिरकारी कृतास्पदः तस्माद्रसायनैरेनं प्रायशः समुपाचरेत्। जलाग्निद्रुमशैलेभ्यो विषमेभ्यश्च तं सदा रक्षेत् उन्मादिनं चैव सद्यः प्राणहराहिते। हेतुं कुर्वन्ति अपस्मारं दोषाः प्रकुपिता यथा सामान्यतः पृथक्त्वाच्च लिङ्गं तेषां च भेषजं महागदसमुत्थानं लिङ्गं चौवाच सौषधं मुनिर्व्याससमासाभ्याम् अपस्मार चिकित्सिते। इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अप्राप्ते दृढबलसम्पूरिते चिकित्सास्थाने अपस्मार चिकित्सितं नाम 10मो अध्यायः। धन्यवादः।